वयं भारतस्य जना भारतं सम्पूर्णप्रभुत्व सम्पन्नं समाजवादिनं संप्रदाय निरपेक्षं लोकतंत्रात्मकं गणराज्यं विधातुं तस्य समस्तान् नागरिकाश्च सामाजिकं आर्थिकं राजनीतिकं च समतां प्राप्युतं तेषु सर्वेषु च व्यक्तिगौरवस्य राष्ट्रस्य एकताया अखण्डतायाश्च सुनिश्चियाकां बन्धुतां वर्धयितुं कृत दृढ़संकल्पा अस्याम अस्मदीयायाम संविधान समायाम अद्य ख्रिस्तीय नवचत्वारिंशते अधिकं नवदशशतं तमे वर्षे नवंबर मासस्य षड्विंशति एतेन इदं संविधानं अंगीकृतं अधिनियमितं आत्मार्थितं च कुर्महे। जय हिंद।